अथ सप्तमोऽध्यायः। नारद उवाच एवं दैत्यसुतैः पृष्टो महाभागवतोऽसुरः उवाच स्मयमानस्तान् स्मरन् मदनुभाषितं। प्रह्लाद उवाच पितरि प्रस्थितेऽस्माकं तपसे मन्दराचलं युद्धोद्यमं परं चक्रुर्विबुधा दानवान् प्रति पिपीलिकैरहिरिव दिष्ट्या लोकोपतापनः पापेन पापो भक्षीति वादिनो वासवादयः तेषामतिबलोद्योगं निशम्यासुरयूथपाः वध्यमानाः सुरैर्भीता दुद्रुवुः सर्वतो दिशं कलत्रपुत्रमित्राप्तान् गृहान् पशुपरिच्छदान् नावेक्षमाणास्त्वरिताः सर्वे प्राणपरीप्सवः व्यलुम्पन् राजशिबिरममराजयकाङ्क्षिणः इन्द्रस्तु राजमहिषीं मातरं मम चाग्रहीत् नीयमानां भयोद्विग्नां रुदतिं कुररीमिव यदृच्छया गतस्तत्र देवर्षिर्ददृशे पथि प्राहमैनां सुरपते नेतुमर्हस्य नागसं मुञ्च मुञ्च महाभाग सतिं परपरिग्रहम्। इन्द्र उवाच आस्ते स्या जठरे वीर्यमविषह्यं सुरद्विषः आस्यतां यावत् प्रसवं मोक्ष्येऽर्थ पदवीं गतः। नारद उवाच अयं निष्किल्बिषः साक्षान् महाभागवतो महान् त्वया न प्राप्स्यते संस्थामनन्तानुचरो बली इत्युक्तस्तां विहायेन्द्रो देवर्षेर्मानयन् वचः अनन्तप्रियभक्त्यैनां परिक्रम्य दिवं ययौ ततो नो मातरमृषिः समानीय निजाश्रमम् आश्वास्ये होष्यतां वत्से यावत्ते भर्तुरागमः तथेत्यवात्सिद्देवर्षेरन्तिसाप्यकुतो भया यावद्दैत्यपतिर्घोरात् तपसो न न्यवर्तत ऋषिं पर्यचरत्तत्र भक्त्या परमया सती अन्तर्वत्नी स्वगर्भस्य क्षेमायच्छा प्रसूतये ऋषिः कारुणिकस्तस्याः प्रादादुभयमीश्वरः धर्मस्य तत्त्वं ज्ञानं च मामप्युद्दिश्य निर्मलं तत्तु कालस्य दीर्घत्वात् स्त्रीत्वान् मातुस्तिरो दधे ऋषिणानुगृहीतं मां नाधुनाप्यजहात् स्मृतिः भवतामपि भूयान्मे यदि श्रद्धधते वचः वैशारदीधिः श्रद्धातः स्त्रीबालानां च मे यथा जन्माद्याषडिमे भावा दृष्टा देहस्य नात्मनः फलानामिव वृक्षस्य कालेनेश्वरमूर्तिना आत्मा नित्यो व्ययः शुद्धः एकः क्षेत्रज्ञ आश्रयः अविक्रियः स्वदृग्हेतुर्व्यापको संज्ञनावृतः एतैर्द्वादशभिर्विद्वानात्मनो लक्षणैः परैः अहं ममेत्य सद्भावं देहादौ मोहजं त्यजेत् स्वर्णं यथाग्रावसु हेमकारः क्षेत्रेषु योगैस्तदभिघ्न आप्नुयात् क्षेत्रेषु देहेषु तथात्मयोगैरध्यात्मविद्ब्रह्मगतिं लभेत अष्टौ प्रकृतयः प्रोक्तास्त्रय एव हि तद्गुणाः विकाराः षोडशाचार्यैः पुमानेकः समन्वयात् देहस्तु सर्वसङ्घातो जगत्तस्थुरिति द्विधा अत्रैव मृग्यः पुरुषो नेति नेतीत्यतत्यजन् अन्वयव्यतिरेकेण विवेकेनोषतात्मना सर्गस्थानसमाम्नायैर्विमृशद्भिरसत्वरैः बुद्धिर्जागरणं स्वप्नः सुषुप्तिरिति वृत्तयः तायेनैवानुभूयन्ते सोऽध्यक्षः पुरुषः परः एभिस्त्रिवर्णैः पर्यस्तैर्बुद्धिभेदैः क्रियोद्भवैः स्वरूपमात्मनो बुद्ध्येद्गन्धैर्वायुमिवान्वयात् एतद्वारो हि संसारो गुणकर्मनिबन्धनः अज्ञानमूलो पार्थोऽपि पुंसः स्वप्न इवेश्यते तस्माद्भवद्भिः कर्तव्यं कर्मणां त्रिगुणात्मनां बीजनिर्हरणं योगः प्रवाहो परमो धियः तत्रोपायसहस्राणामयं भगवतोदितः यदीश्वरे भगवती यथा यैरञ्जसा रतिः गुरुशुश्रूषया भक्त्या सर्वलब्धार्पणेन च संगेन साधुभक्तानामीश्वराराधनेन च श्रद्धया तत्कथायां च कीर्तनैर्गुणकर्मणां तत्पादाम्बुरुहध्यानात् तल्लिङ्गेक्षार्हणादिभिः हरिः सर्वेषु भूतेषु भगवानास्त ईश्वरः इति भूतानि मनसा कामैस्तैः साधु मानयेत् एवं निर्जितषड्वर्गैः क्रियते भक्तिरीश्वरे वासुदेवे भगवती यया संलभते रतिम् निशम्य कर्माणि गुणान् तुल्यान् वीर्याणि लीलातनुभिकृतानि यदाति हर्षोत्पुलकाश्रुगद्गदं प्रोत्कण्ठ उद्गायति रौति नृत्यति।
यदाग्रहग्रस्त इव क्वचिद्धसत्याक्रन्दते ध्यायति वन्दते जनं मुहुश्वसन् वक्ति हरे जगत्पते नारायणेत्यात्ममतिर्गतत्रपः तदा पुमान्मुक्तसमस्तबन्धनस्तद्भावभावानुकृताशयाकृतिः निर्दग्धबीजानुशयो महीयसा भक्तिप्रयोगेण समेत्यधोक्षजम् अधोक्षजालम्भमिहाशुभात्मनः शरीरिणः संसृतिचक्रशातनम् तद्ब्रह्मनिर्वाणसुखं विदुर्बुधास्ततो भजध्वं हृदये हृदीश्वरम् कोटिप्रयासोऽसुरबालका हरेरुपासने स्वे हृदि छिद्रवत्सतः स्वस्यात्मनः सख्युरशेषदेहिनां सामान्यतः किं विषयोपपादनैः रायः कलत्रं पशवस्सुतादयो गृहामही कुञ्जरकोशभूतयः सर्वेऽर्थकामाः क्षणभङ्गुरायुषः कुर्वन्ति मर्त्यस्य कियत्प्रियं चलाः एवं हि लोकाः क्रतुभिः कृता अमीक्षैष्णवः सातिशया न निर्मलाः तस्माददृष्टश्रुतदूषणं परं भक्त्यैकयेशं भजतात्मलब्धये यदध्यर्थ्येह कर्माणि विद्वन्मान्यसकृन्नरः करोत्यतो विपर्यासममोघं विन्दते फलम् सुखाय दुःखमोक्षाय संकल्प इह कर्मिणः सदाप्नोति हया दुःखमनीहायः सुखावृतः कामान् कामयते काम्यैर्यदर्थमिह पूरुषः स वै देहस्तु पारक्यो भङ्गुरो यात्युपैति च किमु व्यवहितापत्यदारागारधनादयः राज्यं कोशगजामात्य भृत्याप्ता ममतास्पदाः किमेतैरात्मनस्तुच्छैः सह देहेन नश्वरैः अनर्थैरर्थसङ्काशैर्नित्यानन्दमहोदधेः निरूप्यतामिह स्वार्थः कियान् देहभृतोऽसुराः निषेकादिष्वस्थासु क्लिश्यमानस्य कर्मभिः कर्माण्यारभते देही देहेनात्मानुवर्तिना कर्मभिस्तनुते देहमुभयं त्वविवेकतः तस्मादर्थाश्च कामाश्च धर्माश्च यदपाश्रयाः भजतानीहयात्मानमनीहं हरिमीश्वरं सर्वेषामपि भूतानां हरिरात्मेश्वरः प्रियः भूतैर्महद्भिः स्वकृतैः कृतानां जीवसंज्ञितः देवोऽसुरो मनुष्यो वा यक्षो गन्धर्व एव च भजन्मुकुन्दचरणं स्वस्तिमान् स्याद्यथा वयं नालं द्विजत्वं देवत्वं ऋषित्वं वा सुरात्मजाः प्रीणनाय मुकुन्दस्य न वृत्तं न बहुघ्नता न दानं न तपो नेज्या न शौचं न व्रतानि च प्रीयते मलया भक्त्या हरिरन्यद्विडम्बनं ततो हरौ भगवती भक्तिं कुरुत दानवाः आत्मौपम्येन सर्वत्र सर्वभूतात्मनीश्वरे दैतेया यक्षरक्षांसि स्त्रियः शूद्रा व्रजौकसः खगा मृगाः पापजीवाः सन्ति ह्यच्युततां गताः एतावानेव लोकेऽस्मिन् पुंसः स्वार्थः परस्मृतः एकान्तभक्तिर्गोविन्दे यत्सर्वत्र तदीक्षणम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे प्रह्लादानुचरिते दैत्यपुत्रानुशासनं नाम सप्तमोऽध्यायः।